रामो राजमनिः सदा विजयते रामं रमेशं भजे रामेणाभिहिता निशाचरचमूः रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। नमो नमः। तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान्। कैलास महोदय। तस्य सज्जनयन् हर्ष ओके सॉरी तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्छैः शङ्खं दद्मौ प्रतापवान् कुरु वृद्धः ओके कुरु वृद्धः पितामहः मोहना भगिनी। सिंहनादम् ओके मोहना भगिनी। तस्य सञ्जनयन् हर्षं कुरु वृद्धपितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान्। भगिनी सञ्जनयन् हर्षं। सञ्जनयन् हर्षं यन् हर्षं सञ्जनयन् हर्षं इंगिल इन् यन् हर्षं ओके ओके सञ्जनयन् हर्षम् अप्रो कुरु वृद्धः पितामहः कुरु वृद्ध वृद्धः पितामहः वृद्ध पितामहः भगिनी इंगे ஒரு if sound வரணும் वृद्धः पितामहः ओके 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 तस्य सञ्जनयन् हर्षं कुरु वृद्धस्पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् शङ्खं दद्मौ शङ्खं दद्मौ गैल ख शङ्खं शङ्खं दद्मौ प्रतापवान् दद्मौ प्रतापवान् आम् सम्यक् Thank you. विनोद महोदय आम् तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मो प्रतापवान् can you recite the first line तस्य सञ्जनयन् हर्षं सञ्जनयन् हर्षं तस्य सञ्जनयन् हर्षं सञ्जनयन् हर्षं तस्य सञ्जनयन् हर्षं कुरु वृद्धपितामहः कुरु वृद्धः पितामहः कुरु वृद्धपितामहः not is महोदय if कुरु वृद्धः पितामहः कुरु वृद्धपितामहः करेक्ट
सिंहनादं विनोद्यैः शङ्खं विनद्योच्चैः विनद्योच्चैः शङ्खं दद्मो प्रतापवान् शङ्खं दद्मौ शङ्खं दद्मौ प्रतापवान् सम्यक् दक्षा भगिनी तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् शङ्खं शङ्खं दद्मौ प्रतापवान् शङ्खं शङ्खम् आम् उत्तमं शङ्खम् सम्यक् ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् हर्षप्रदा हर्षप्रदा ततः शङ्काश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः शङ्खाश्च ततः शङ्खाश्च भैर्यश्च भैर्यश्च पणवानकगोमुखाः सशब्दस्तु मुलोऽभवत् Can you recite the first line again? ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः उत्तमं तेजल भगिनी ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् उत्तमं सुनीता लालवणी भगिनी ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् भवत् आम् उत्तमं धन्यवादः आम् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः बीना राघवन भगिनी बीना राघवन भगिनी ततः श्वेतैर्हयैर्युक्ते महतिस्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः ततः श्वेतैर्हयैर्युक्ते ततः श्वेतैर्हयैर्युक्ते श्वेतैर्हयैर्युक्ते श्वेतैर्हयैर् It is not A, Bhagini. It is I.
श्वेतैर् श्वेतैर् ओके तथा श्वेतैर् हयैर्युक्तै हयैर् महत् here it is a yukte ओके here it is श्वेतैर् हयैर्युक्ते तथा श्वेतैर् हयैर्युक्ते महतिस्यन्दने स्थितौ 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 second line माधवाः पाण्डवाश्चैव माधवः पाण्डवश्चैव माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः the second dha has to be stressed pradadhmatuhu प्रदध्मतुः दिव्यशङ्खौ प्रदध्मतुः pradadhmatuhu प्रदध्मतुः उत्तमम् Thank you. लक्ष्मी भगिनी तदस्वेदयर्हयर्युक्ते मगधिष्यन्तने स्थितौ माधव पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदध्मतुः भगिनी ततश्वेतैर्हयैर्युक्ते ततस्वेतैर्हयैर्युक्ते அப்புறம் இங்க ஸ்யந்தனே திருப்பி சொல்லுங்க तदस्वेदयर्हयर्युक्ते ஷா பகினி ததஸ்வேதைர் ततस्वेतयर्हयर्युक्ते मगधिष्यन्तने स्थितौ महतिस्यन्दने मगधिष्यन्तने तदस्वेतयर्हयर्युक्ते मगधिष्यन्तने स्थितौ माधव पाण्डवाश्चैव पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः शङ्खौ सम्यक् सुषामा भगिनी आम् ततश्वेतैर्हयैर्युक्ते महातिस्यन्दने स्थितौ माधव पाण्डवश्चैव दिव्यो शङ्खौ प्रदध्मतुः श्वेतैर्हयैर्युक्ते ततश्वेतैर्हयैर्युक्ते there is no extra yai bagini it is just shwetairhayairyukte श्वेतैर्हयैर्युक्ते then the second line can you recite the second line? माधव पाण्डवश्चैव माधवः पाण्डवश्चैव माधव पाण्डवश्चैव माधवः if sound माधवः पाण्डवश्चैव माधव पाण्डवश्चैव दिव्यो शङ्खौ प्रदध्मतुः दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः कृतिका भगिनी पाञ्चजन्यं हृषीकेशः देवदत्तं
धनञ्जयः पौन्द्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः। उत्तमं। देविका भगिनी। पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः। इनी पाञ्चजन्यं। पाञ्चजन्यं पाञ्चजन्यं அப்புறம் இங்க தத்மௌ. धत्मौ धत्मौ செகண்ட் தான் எழுதணும். தத்மௌ. दत् दत्मौ ஆம், உத்தமம். दत्मौ। भूमि पटेल भगिनी। पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः। उत्तमं। दीपाली भगिनी। पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्मा वृकोदरः। दद्मौ भगिनी। दद्मो पौण्ड्रं दद्मो दद्मो दद्मौ दद्मो। अस्तु। गिरीश महोदय। गिरीश महोदय। हार्दिक पोकर। पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः। धनञ्जयः। धनञ्जयः। That dha has to be stressed. Dhananjayah. धनञ्जयः। Then dadmau mahashankham. दद्मौ महाशङ्खं भीमकर्मा। भीमकर्मा भीमकर्मा। भीमकर्मा। आम्, सम्यक्। धन्यवाद। अनंत विजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ। सोमशुक्ला भगिनी। अनंत विजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ। अनंत विजयं राजा। अनंत विजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च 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 सहदेवश्च
सहदेवश्च नकुलः सहदेवश्च सुघोषमणिपुष्पकौ Not sh, it is Sughosha. सुघोषमणिपुष्पकौ Damayanti Rawat Bhagini. आं महोदय। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलस्य देवश्च सुघोषमणिपुष्पकौ सहदेवश्च सम्यक्. नकुलः सहदेवश्च नकुलः सहदेवश्च. माधुरी भगिनी. अनंत विजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ. भगिनी कुन्तीपुत्रो. कुन्तीपुत्रो युधिष्ठिरः. युधिष्ठिरः. आम्, उत्तमम्. मोहना भगिनी. अनंत विजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ. उत्तमम्. थैंक यू. आम्, एकनिमिषम्. सीमा भगिनी. अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुघोषमणिपुष्पको युधिष्ठिरः And here युधिष्ठिरः Then in the second line, Sughoshamanipushpakau. सुघोषमणिपुष्पको सुघोषमणिपुष्पको पुष्पको. अस्तु, शर्मिला भगिनी. हरि ओम जी. अदे सोल्टा जी. आनंद विजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुघोषमणिपुष्पकौ. भगिनी कुन्तीपुत्रो. आम्, उत्तमम्. काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः. तेजल भगिनी. काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः. उत्तमम्. आशा भगिनी.
काश्चश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः। तमम देविका भगिनी काश्यश्च परमेश्वास sorry कास्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः। विराटश्च काश्यश्च काश्यश्च भगिनी सेकेंड लाइन है धृष्टद्युम्नो विराटश्च दृष्टद्युम्नो विराटश्च तमम जीवल काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः। Can you say the first line? काश्यश्च परमेश्वासः शिखण्डी च महारथः। Second line. Can you decide the second line? Yes. धृष्टद्युम्नो विराटश्च धृष्टद्युम्नो धृष्टद्युम्नो विराटश्च विराटश्च सात्यकिश्चापराजितः। Ma'am, can you repeat once again? सात्यकिश्चापराजितः। सात्यकिश्चापराजितः। तमम धन्यवादः। दमयंती पटेल भगिनी काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः। तमम सुनीता लालवणी भगिनी काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः। तमम धन्यवाद। द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक्। तेजल भगिनी द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः
शङ्खान् दद्मुः पृथक् पृथक् उत्तमम् बीना मक्वाना भगिनी बीना मक्वाना भगिनी सर्वेश द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खं दद्मुः पृथक् पृथक् शङ्खान् दद्मुः पृथक् पृथक् शङ्खान् दद्मुः पृथक् पृथक् उत्तमम् दीपाली भगिनी द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् दद्मुः पृथक् पृथक् शङ्खान् दद्मुः पृथक् पृथक् not dadmu it is dadmuf पृथक् पृथक् शङ्खान् दद्मुः पृथक् पृथक् सम्यक् वर्षा द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् दद्मुः पृथक् पृथक् दद्मुः पृथक् पृथक् ललिता भगिनी नमस्ते जी द्रुपदो द्रौपदेयाश्च सर्वक्षपृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् बाहुः महाबाहुः महाबाहुः शङ्खान् दद्मुः पृथक् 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 आम् उत्तमम् धन्यवादः जी आम् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् दक्षा भगिनी सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् आम् भगिनी हृदयानि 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 आम् and here saghosho सघोषो सघोषो घोषो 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 आम् सम्यक् सोमशुक्ला भगिनी
सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुदनादयन्। लाइन बहिनी फिर से आम सघोषोधार्तराष्ट्राणां हृदयानि राष्ट्राणाम सघोषोधार्तराष्ट्राणां not dharta हृदया rashtraणाम, it is dharta rashtraणाम. धार्तराष्ट्राणां सम्यक धार्तराष्ट्राणां हृदयानि माधुरी बहिनी सघोषोद्धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्। बहु समीचीनं. कुशी पटेल सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयन् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्। पृथिवीं पृथिवीं वीं वीं आम पृथिवीं आम उत्तमम्. अथ अस्तु